ॐ अथ श्री बगलामुखी स्तोत्रम्। श्रीगणेशाय नमः। विनियोगः। ॐ अस्य श्री बगलामुखी स्तोत्रस्य नारद ऋषिः, श्री बगलामुखी देवता, त्रिष्टुप् छन्दः। मम सन्निहितानां विरोधिनां दुष्टानां वाङ्मुख पद बुद्धिनां स्तंभनार्थे श्री महामाया बगलामुखी वरप्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। सौवर्णासन संस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभाङ्गरुचिं शशाङ्कमुकुटां सचम्पकस्रग्युतां हस्तैर्मुद्गरपाशवज्ररसनां संबिभ्रतीं भूषणैः व्याप्ताङ्गीं बगलामुखीं त्रिजगतां संस्तम्भिनीं चिन्तयेत्। अथ स्तोत्रम्। मध्ये सुधाब्धिमणिमण्डपरत्नवेद्यां सिंहासनोपरि गतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गीं देवीं भजामि धृतमुद्गरवैरिजिह्वां जिह्वाग्रमादाय करेण देवीं वामेन शत्रून् परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढ्यां द्विभुजां नमामि। चलत्कनककुण्डलोल्लसितचारुगण्डस्थलां लसत्कनकचम्पकद्युतिमदिन्दुबिम्बाननां गदाहतविपक्षकां कलितलोलजिह्वां चलां स्मरामि बगलामुखीं विमुखवाङ्मनःस्तम्भिनीम्। पीयूषोदधिमध्यचारुविलसद्रत्नोज्ज्वले मण्डपे तत्सिंहासनमूलपतितरिपुं प्रेतासनाध्यासिनीं स्वर्णाभां करपीडितानिरसनां भाम्यद्गदां विभ्रमां यस्त्वां ध्यायति यान्ति तस्य विलयं सद्योऽथ सर्वापदः। देवी त्वच्चरणाम्बुजार्चनकृते यः पीतपुष्पाञ्जलिं मुद्रावामकरे निधाय मननं मन्त्रो मनोज्ञाक्षरम् पीताध्यानपरोऽथ कुम्भकवशाद्बीजं स्मरेत् पार्थिवम् तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात्। आदिमूकतिरङ्कतिक्षितिपतिर्वैश्वानरः शीतति क्रोधी शाम्यति दुर्जनः सुजनति क्षिप्रानुगः खञ्जति गर्वी खर्वति सर्वविच्च जडति त्वन्यन्त्रणायन्त्रितः। श्रीनित्ये बगलामुखी प्रतिदिनं कल्याणि तुभ्यं नमः। मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रवादिनियन्त्रणं त्रिजगतां जैत्रं च चित्रं च ते। मातः श्रीबगलेति नाम ललितं यस्यास्ति जन्तोर्मुखे त्वन्नामस्मरणेन संसदि मुखस्तम्भो भवेद्वादिनाम्। दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं भूभृत्सन्नमनं त्रयं चेतः शमाकर्षणं सौभाग्यैकनिकेतनं समदृशां कारुण्यपूर्णे क्षणे मृत्योर्वारणमाविरस्तु पुरतो मातस्त्वदीयं वपुः। मातर्भञ्जय मद्विपक्षवदनं जिह्वां च सङ्कीलय ब्राह्मीं यन्त्रयदैत्यदेव भीषणामुग्रां मतिं स्तम्भय शत्रुंश्चूर्णय देवि तीक्ष्णगदया गौराङ्गि पीताम्बरे विघ्नोघं बगले हर प्रणमतां कारुण्यपूर्णे क्षणे। मातर्भैरवि भद्रकालि विजये वाराहि विश्वाश्रये श्रीविद्ये समये महेशि बगले कामेशि वामे रमे मातङ्गी त्रिपुरे परात्परतरे स्वर्गापवर्गे प्रदे दासोऽहं शरणागतः करुणया विश्वेश्वरि त्राहि माम्। त्वं विद्या परमा त्रिलोकजननी विघ्नोघविध्वंसिनी योषाकर्षणकारिणी त्रिजगतामानन्दसंवर्धिनी दुष्टोच्चाटनकारिणी पशुमनः सम्मोहसन्दायिनी। जिह्वाकीरनभैरवी विजयते ब्रह्मास्त्रविद्यापरा। पीतवस्त्रवसनाभरिदेहप्रेतजासननिवेशितदेहां फुल्लपुष्परविलोचनरम्यां दैत्यजालदहनोज्ज्वलभूषां पर्यङ्कोपरिलसद्विभुजां कम्बुहेमनतकुण्डललोलां वैरिर्निर्दलकारणयोषां चिन्तयामि बगलां हृदयाब्जे। यत्कृतं जपसन्ध्यानं चिन्तनं परमेश्वरी शत्रूणां स्तम्भनार्थाय तद्गृहाण नमोऽस्तु ते। इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम्। विनियोगः। ॐ अस्य श्री बगलामुखी स्तोत्रस्य नारद ऋषिः, श्री बगलामुखी देवता, त्रिष्टुप् छन्दः, मम सन्निहितानां विरोधिनां दुष्टानां वाङ्मुख पद बुद्धिनां स्तम्भनार्थे श्री महामाया बगलामुखी वरप्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। सौवर्णासन संस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभाङ्गरुचिं शशाङ्कमुकुटां सचम्पकस्रग्युतां हस्तैर्मुद्गरपाशवज्ररसनां संबिभ्रतीं भूषणैः व्याप्ताङ्गीं बगलामुखीं त्रिजगतां संस्तम्भिनीं चिन्तयेत्। अथ स्तोत्रम्। मध्ये सुधाब्धिमणिमण्डपरत्नवेद्यां सिंहासनोपरि गतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गीं देवीं भजामि धृतमुद्गरवैरिजिह्वां जिह्वाग्रमादाय करेण देवीं वामेन शत्रून् परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढ्यां द्विभुजां नमामि। चलत्कनककुण्डलोल्लसितचारुगण्डस्थलां लसत्कनकचम्पकद्युतिमदिन्दुबिम्बाननां गदाहतविपक्षकां कलितलोलजिह्वां चलां स्मरामि बगलामुखीं विमुखवाङ्मनःस्तम्भिनीम्। पीयूषोदधिमध्यचारुविलसद्रत्नोज्ज्वले मण्डपे तत्सिंहासनमूलपतितरिपुं प्रेतासनाध्यासिनीं स्वर्णाभां करपीडितारिरसनां भाम्यद्गदां विभ्रमां यस्त्वां ध्यायति यान्ति तस्य विलयं सद्योऽथ सर्वापदः। देवी त्वच्चरणाम्बुजार्चनकृते यः पीतपुष्पाञ्जलिं मुद्रावामकरे निधाय मननं मन्त्रो मनोज्ञाक्षरम् पीताध्यानपरोतकुम्भकवशाद्बीजं स्मरेत् पार्थिवम् तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तक्षादीमूकतिरङ्कति क्षितिपतिर्वैश्वानरः शीतति क्रोधी शाम्यति दुर्जनः सुजनति क्षिप्रानुगः खञ्जति गर्वी कर्वति सर्वविच्च जडति त्वन्यन्त्रणायन्त्रितः। श्रीनित्ये बगलामुखी प्रतिदिनं कल्याणि तुभ्यं नमः। मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रवादिनियन्त्रणं त्रिजगतां जैत्रं च चित्रं च ते। मातः श्रीबगलेति नाम ललितं यस्यास्ति जन्तोर्मुखे त्वन्नामस्मरणेन संसदि मुखस्तम्भो भवेद्वादिनाम्। दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं भूभृत्सन्नमनं त्रयन्निगदिशां चेतः शमाकर्षणं सौभाग्यैकनिकेतनं समदृशां कारुण्यपूर्णे क्षणे मृत्योर्वारणमाविरस्तु पुरतो मातस्त्वदीयं वपुः। मातर्भञ्जय मद्विपक्षवदनं जिह्वां च सङ्कीलय ब्राह्मीं यन्त्रे दैत्यदेव भीषणामुग्रां मतिं स्तम्भय शत्रूंश्चूर्णय देवि तीक्ष्णगदया गौराङ्गि पीताम्बरे विघ्नोघं बगले हर प्रणमतां कारुण्यपूर्णे क्षणे। मातर्भैरवि भद्रकालि विजये वाराहि विश्वाश्रये श्रीविद्ये समये महेशि बगले कामेशि वामे रमे। मातङ्गी त्रिपुरे परात्परतरे स्वर्गापवर्गे प्रदे। दासोऽहं शरणागतः करुणया विश्वेश्वरि त्राहि माम्। त्वं विद्या परमा त्रिलोकजननी विघ्नोघविध्वंसिनी योषाकर्षणकारिणी त्रिजगतामानन्दसंवर्धिनी दुष्टोच्चाटनकारिणी पशुमनः सम्मोहसन्दायिनी जिह्वाकीरण भैरवी विजयते ब्रह्मास्त्र विद्यापरा। पीतवस्त्रवसनाभरि देह प्रेतजासन निवेशित देहां फुल्लपुष्परविलोचन रम्यां दैत्यजालदहनोज्ज्वलभूषां पर्यङ्कोपरिलसद्विभुजां कम्बुहेमनतकुण्डललोलां वैरिर्निर्दलकारणयोषां चिन्तयामि बगलां हृदयाब्जे। यत्कृतं जपसन्ध्यानं चिन्तनं परमेश्वरी शत्रूणां स्तम्भनार्थाय तद्गृहाण नमोऽस्तु ते। इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम्। विनियोगः। ॐ अस्य श्री बगलामुखी स्तोत्रस्य नारद ऋषिः, श्री बगलामुखी देवता, त्रिष्टुप् छन्दः, मम सन्निहितानां विरोधिनां दुष्टानां वाङ्मुख पद बुद्धिनां स्तम्भनार्थे श्री महामाया बगलामुखी वरप्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। सौवर्णासन संस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभाङ्गरुचिं शशाङ्कमुकुटां सचम्पकस्रग्युतां हस्तैर्मुद्गरपाशवज्ररसनां संबिभ्रतीं भूषणैः व्याप्ताङ्गीं बगलामुखीं त्रिजगतां संस्तम्भिनीं चिन्तयेत्। अथ स्तोत्रम्। मध्ये सुधाब्धिमणिमण्डपरत्नवेद्यां सिंहासनोपरि गतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गीं देवीं भजामि धृतमुद्गरवैरिजिह्वां जिह्वाग्रमादाय करेण देवीं वामेन शत्रून् परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढ्यां द्विभुजां नमामि। चलत्कनककुण्डलोल्लसितचारुगण्डस्थलां लसत्कनकचम्पकद्युतिमदिन्दुबिम्बाननां गदाहतविपक्षकां कलितलोलजिह्वां चलां स्मरामि बगलामुखीं विमुखवाङ्मनःस्तम्भिनीम्। पीयूषोदधिमध्यचारुविलसद्रत्नोज्ज्वले मण्डपे तत्सिंहासनमूलपतितरिपुं प्रेतासनाध्यासिनीं स्वर्णाभां करपीडितानिरसनां भाम्यद्गदां विभ्रमां यस्त्वां ध्यायति यान्ति तस्य विलयं सद्योऽथ सर्वापदः। देवी त्वच्चरणाम्बुजार्चनकृते यः पीतपुष्पाञ्जलिं मुद्रावामकरे निधाय मननं मन्त्रो मनोज्ञाक्षरम् पीताध्यानपरोऽथ कुम्भकवशाद्बीजं स्मरेत् पार्थिवम् तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तक्षादीमूकतिरङ्कति क्षितिपतिर्वैश्वानरः शीतति क्रोधी शाम्यति दुर्जनः सुजनति क्षिप्रानुगः खञ्जति गर्वी खर्वति सर्वविच्च जडति त्वन्यन्त्रणायन्त्रितः। श्रीनित्ये बगलामुखी प्रतिदिनं कल्याणि तुभ्यं नमः। मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रवादिनियन्त्रणं त्रिजगतां जैत्रं च चित्रं च ते। मातः श्रीबगलेति नाम ललितं यस्यास्ति जन्तोर्मुखे त्वन्नामस्मरणेन संसदि मुखस्तम्भो भवेद्वादिनाम्। दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं भूभृत्सन्नमनं त्रयं चेतः शमाकर्षणं सौभाग्यैकनिकेतनं समदृशां कारुण्यपूर्णे क्षणे मृत्योर्वारणमाविरस्तु पुरतो मातस्त्वदीयं वपुः। मातर्भञ्जय मद्विपक्षवदनं जिह्वां च सङ्कीलय। ब्राह्मीं यन्त्रे दैत्यदेव भीषणामुग्रां मतिं स्तम्भय। शत्रुंश्चूर्णय देवि तीक्ष्णगदया गौराङ्गि पीताम्बरे विघ्नोघं बगले हर प्रणमतां कारुण्यपूर्णे क्षणे। मातर्भैरवि भद्रकालि विजये वाराहि विश्वाश्रये श्रीविद्ये समये महेशि बगले कामेशि वामे रमे। मातङ्गी त्रिपुरे परात्परतरे स्वर्गापवर्गे प्रदे दासोऽहं शरणागतः करुणया विश्वेश्वरि त्राहि माम्। त्वं विद्या परमा त्रिलोकजननी विघ्नोघविध्वंसिनी योषाकर्षणकारिणी त्रिजगतामानन्दसंवर्धिनी दुष्टोच्चाटनकारिणी पशुमनः सम्मोहसन्दायिनी जिह्वाकीरनभैरवी विजयते ब्रह्मास्त्रविद्यापरा। पीतवस्त्रवसनाभरिदेहप्रेतजासननिवेशितदेहां फुल्लपुष्परविलोचनरम्यां दैत्यजालदहनोज्ज्वलभूषां पर्यङ्कोपरिलसद्विभुजां कम्बुहेमनतकुण्डललोलां वैरिर्निर्दलकारणयोषां चिन्तयामि बगलां हृदयाब्जे। यत्कृतं जपसन्ध्यानं चिन्तनं परमेश्वरी शत्रूणां स्तम्भनार्थाय तद्गृहाण नमोऽस्तु ते। इति श्रीबगलामुखी स्तोत्रं सम्पूर्णम्।